त्वयि विहरणलोले बालजालै प्रलम्बः प्रमथनसविलम्बे देनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काव्यमीशां बभूवुः। अनधिगतनिदागा क्रौर्यवृन्दावनान्तात् बहिरिदमुपयान्ताः काननं देनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मतापा प्रसरविसरदम्बस्याकुलास्तम्भमापुः। तदनु सह सहायैर्दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्यसञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमाणे तु मारात् त्वयि गतवती सर्वतोऽग्निर्जृम्भे सकलहरिति दीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्ग अर्धदग्धायि वार्ताः। अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगता स्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु वनुदवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्त भाण्डीरदेशे। जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बदनानाविलासः। पुनरपि विपिनान्ते प्राचरः पाटलादि प्रसवनिकरमात्रा ग्राह्यघर्मानुभावे त्वयि विमुखविवोचैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्चोषयन्तं तव भुजवदुदुञ्चत् भूरि तेजः प्रवाहं तपसमयमनैषीर्यामुनेस्थलेषु तदनु जलदजालैः तदनु जलदजालैः विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषी। कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेक काकुभिः स्तोत्रकारी स्फुटकुटजकदम्बा सोमपुष्पाञ्जलिं च प्रविदधधनुभेजे देवगोवर्धनोऽसौ। अत शरदमुपेतां भवद्भक्तचेतो अत शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपदे त्वं देहि मे देहसौख्यम्। त्वयि विहरणलोले बालजालै प्रलम्बः प्रमथनसविलम्बे देनवस्वैरचाराः।